श्रीमद् वाल्मीकि रामायणं बालकाण्डं त्रिसप्ततितमः सर्गः। जनकः कृतम् आङ्गलिकवेषैः कुमारैः सह दशरथं विवाहमण्डपं निनाय। वसिष्ठो विश्वामित्रशतनन्दौ पुरस्कृत्य वैवाहिकम् उपचक्राम। धृतदानोदकाः रामादयः सीतादिपाणिजगृहुः प्राप्तमोदाश्च देवाः नृत्यगानपुरस्सरं सुरतरुकुसुमानि ववृषुः। यस्मिन् स्तुतिवसे राजा चक्रे गोदानमुत्तमं तस्मिन् स्तुतिवसे वीरो युधाजित् समुपेयिवान्। पुत्रः केकयराजस्य साक्षात् भरतमातुलः। दृष्ट्वा पृष्ट्वा च कुशलं राजानमिदमब्रवीत्। केकयाधिपति राजा स्नेहात् कुशलमब्रवीत्। येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयत्। येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयम्। स्वस्त्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः। तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन। श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान्। मिथिलामुपयातांस्तु त्वया सह महीपते। त्वरयाभ्युपयातोऽहं द्रष्टुकामस्व सुसुतम्। अथ राजा दशरथः प्रियातिभिमुपास्थितम्। दृष्ट्वा परमसत्कारैः पूजनार्ह अपूजयत्। ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः। प्रभाते पुनरुत्थाय कृत्वा कर्माणि तत्त्ववित्। ऋषींस्तदा पुरस्कृत्य यज्ञवाटमुपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः। भ्रातृभिः सहितो राम कृतकौतुकमङ्गलः। वसिष्ठं तु पुरस्कृत्वा महर्षीणपरानपि। वसिष्ठो भगवानेत्य वैदेहमिदमब्रवीत्। राजा दशरथो राजन् कृतकौतुकमङ्गलैः। पुत्रैः नरवरश्रेष्ठो दातारमभिकाङ्क्षते। दातृप्रतिगृहीतृभ्यां सर्वार्था सम्भवन्ति। स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम्। इत्युक्तः परमोदारो वसिष्ठेन महात्मना। प्रत्युवाच महातेजा वाक्यं परमधर्मविद्। कस्थितः प्रतिहारो मे कस्याज्ञां सम्प्रतीक्षते। स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव। कृतकौतुक सर्वस्वा वेदिमूलमुपागताः। मम कन्या मुनिश्रेष्ठ दीप्ता वह्नेरिवार्चिषः। सद्योऽहं प्रतीक्षोऽस्मि वेद्यामस्यां प्रतिष्ठितः। अविघ्नं क्रियन्तां सर्वं किमर्थं हि विलम्ब्यते। तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुधान् सर्वान् ऋषिगणानपि। ततो राजा विदेहानं वसिष्ठमिदमब्रवीत्। कारयस्व ऋषे सर्वां ऋषिभिः सह धार्मिक। रामस्य लोकरामस्य क्रियां वैवाहिकीं प्रभो। ततेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः। विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकम्। प्रपामध्ये तु विधिवते वेदिं कृत्वा महातपाः। अलञ्चकारतां वेदिं गन्धपुष्पैः समन्ततः। सुवर्णपालिकाभिश्च चित्रकुम्भैश्च साङ्कुरैः। अङ्कुराढ्यैः शरावैश्च धूपपात्रैः सधूपकैः। शङ्खपात्रैः
सुभिः पात्रैरध्यादिपूजितैः लाजपूर्णैश्च पात्रीभिरक्षतैरपि संस्कृतैः धर्भैः समैः समास्त्रीतीर्य विधिवन् मन्त्रपूर्वकम् अग्निमादाय तं वेद्यां विधिमन्त्रपुरस्कृतं जुहावाग्नौ महातेजा वसिष्ठो मुनिपुङ्गवः ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्ने संस्थाप्य राघवाभिमुखे तदा अब्रवीञ्जनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरी तव प्रति चैनां भद्रन्ते पाणिं गृहीष्व पाणिना प्रतीच्छ चैनां भद्रन्ते पाणिं गृहीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवधुन्दुभिर्निर्घोषः पुष्यवर्ण पुष्पवर्षो महानभूत् एवं दत्त्वा सुतां सीतां मन्त्रोदकपुरस्कृताम् अब्रवीञ्जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणागच्छ भद्रन्ते ऊर्मिलामुद्यतां मया प्रतीच्छपाणिं गृहीष्व मा भूत्कालस्य पर्ययः तमेवमुक्त्वा जनको भरतं चाभ्यभाषत गृहानापाणिं माण्डव्याः पाणिना रघुनन्दन शत्रुघ्नं चापि धर्मात्मा अब्रवीन्मिथिलेश्वरः श्रुतकीर्तिर्महाबाहो पाणिं गृहीष्व पाणिना सर्वे भवन्तः सौभ्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणिन् पाणिभिरस्पृशन् चत्वारस्ते चतसृणां वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणं कृत्वा वेदिं राजानमेव च ऋषीञ्चापि महात्मानः सह भार्या रघुध्वघाः यतोक्तेन ततश्चक्रुर्विवाहं विधिपूर्वकं पुष्पवृष्टिर्महत्यासीद्धन्तरिक्षात् सुभास्वरा दिव्यधुन्दुभिनिर्घोषैः गीतवादित्रनिस्वनैः नृतश्चाप्यसरसङ्घा गन्धर्वाश्च जगुःकलं विवाहे रघुमुख्यानां अदृश्यत ईदृशो वर्तमाने तु तूर्यो दुष्टानि नादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्या महौजसः अथोपकार्यं जग्मुस्ते स भार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घस्य बान्धवः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 73 सर्गः।